श्रीविश्वकर्मास्तोत्रम् विश्वकर्मध्यानम् न भूमिर्न जलच्च न तेजो न च वायवाः नाकाशं न ना च चित्त च न बुद्धिन्द्रियगोचराः न च ब्रह्मा न विष्णुश्च नरुद्रश्च न तारकाः सर्वशून्यानिरालम्बा स्वयं भूता विराटसत् सदा परात्मा विश्वात्मा विश्वकर्मा सदा शिवाः श्रितमध्यतमध्यस्थं ब्रह्मादीसुरसेवितं लोकाध्यक्षं भजेऽहं त्वा विश्वकर्माणमव्ययं प्राकादिमुखोत्पन्नो सनकसनातनाः अभूवन्नस्य प्रत्नस्य सुपर्णस्य नमाम्यहम् अखिलभुवनविजकारणं प्रणवतत्त्वं प्रणवमयं नमाम्यहम् पञ्चवक्त्रं जटाधरम् पञ्चदशविलोचनं सद्यो जाताननं श्वेतं च वामदेवन्तु कृष्णकम् अघोरं रक्तवर्णं च तत्पुरुषं हरितं प्रभम् ईशानं पीतवर्णं च शरीरं हेमवर्णकम् दश महाकायम् कर्णकुण्डलशोभितं पीताम्बरं पुष्पमालं नागयज्ञोपवीतिनम् रुद्राक्षमालासंयुक्तं वाघ्रचर्मोत्तरीयकं पीणाकमक्षमाला च नागशूलवराम्बुजम् वीणाम्बमृकं बाणम् शङ्खचक्रधरं तथा कोटिसूर्यप्रतिकाशं सर्वजीवदयापरम् विश्वेशं विश्वकर्माणं विश्वनिर्माणकारिणं ऋषिभिः सनकाधे स संयुक्तं प्रणमाम्यहम् इति विश्वकर्मस्तोत्रम् सम्पूर्णम् विश्वकर्मास्तकम् निरञ्जनो निराकारः निर्विकल्पो मनोहराः निरामयो निजानन्दाः निर्विघ्नाय नमो नमः अनादीरप्रमेयस्थरूपश्च जया जयाः लोकरूपो जगन्नाथा विश्वकर्मो नमो नमः विश्व नमो विश्वविहाराय नमो विश्वविहारिणे नमो विश्वविधाताय नमस्ते विश्वकर्मणि नमस्ते विश्वरूपाय विश्वभूतायते नमः नमो विश्वात्म भूतात्मन विश्वकर्मन नमोस्तु ते विश्वायु विश्वकर्मा च विश्वमूर्ति परात्पराः विश्वनाथा पिता चैव विश्वकर्मा नमोस्तु विश्वमङ्गलमाङ्गल्या विश्वविद्याविनोदिताः विश्वसञ्चारशाली च विश्वकर्मोन्नमोऽस्तुतेः विश्वेकविधवृक्षश्च विश्वशाखामहाविधाः शाखोपशाखाश्च तथा तद्वृक्षो विश्वकर्मणाः तद्वृक्षा फलसंपूर्णा अक्षोभय परापरा अनुपमानुब्रहांडा बीजमोंकार विश्वकर्माष्टक संपूर्ण आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल ऐकून प्रेस करा धन्यवाद